श्रीलक्ष्मीनृसिंहप्रपत्तिः। यस्याभवद्भक्तजनार्तिहन्तुः पृथुत्वमन्येष्वविचार्यतोर्णम् स्तम्भेऽवतारस्तमनन्यलभ्यम् लक्ष्मीनृसिंहं शरणं प्रपद्ये। श्रीतापनीये प्रतिमप्रभावम् श्रीतैत्तरीये कुचरो गिरिष्ठः इतीव पक्षीन्द्रधराधरस्त्वं लक्ष्मीनृसिंहं शरणं प्रपद्ये। संवर्गविद्याविलसत्स्वरूपं स्तम्भैकडिम्बात्मलसत्प्रभावं त्रैलोक्यसम्पूर्णनृसिंहमूर्तिं लक्ष्मीनृसिंहं शरणं प्रपद्ये। हिरण्यधातारमपि इन्द्रहेतोः हिरण्यहन्तारमभाट्टभागुं शान्तं सताम् उग्रम् असस्तमाजे लक्ष्मीनृसिंहं शरणं प्रपद्ये। सन्तोषहासेन सदा रमायां व्यन्तारणं स्वर्णसटाभिरामं जिह्वादरण्यस्तरमेक्षणान्तं लक्ष्मीनृसिंहं शरणं प्रपद्ये। सञ्चारयोग्यञ्च पदावहन्तं श्रीपादुकाञ्चेञ्चुसुतां रमं च सव्येन हस्तेन परिष्वजन्तं लक्ष्मीनृसिंहं शरणं प्रपद्ये। श्रीमद्वयार्थाह्यममेव सत्यम् इतीव सर्वां प्रतिबोधयन्तं रमानृसिंहं त्वविभक्तरूपं लक्ष्मीनृसिंहं शरणं प्रपद्ये। श्रीवेङ्कटेशेन विवाहकाले सम्पूजितं सर्वविधोपचारैः श्रीचङ्कचक्राभयबाहुदीप्तं लक्ष्मीनृसिंहं शरणं प्रपद्ये। अगोबिलं सानुजयेत्य रामः रमाहरेर्यस्य चकार पूजं पद्यैश्च पञ्चामृतभोग्यशब्दैः लक्ष्मीनृसिंहं शरणं प्रपद्ये। समाश्रयार्तन्त पराधिवर्गं समागते तत्र निवृत्तवक्त्रं शिवाख्यसन्तुष्टकृपार्धनेत्रं लक्ष्मीनृसिंहं शरणं प्रपद्ये। सञ्चारयोग्यं प्रसमीक्ष्य कालं काले कलौ यस्तरया विषिञ्चत् श्रीवासनामानमखो मुनीन्द्रं लक्ष्मीनृसिंहं शरणं प्रपद्ये। समाश्रितानामिह सेवनार्थम् अघोऽभिलेह्यध्यमठे ज्वलन्तं सुवर्णडोलाविलसत्स्वरूपं लक्ष्मीनृसिंहं शरणं प्रपद्ये। श्रीवंशटाराधियतीन्द्रपूर्वैः स्थानेऽभिषिक्तैर्यतिराजचन्द्रैः सम्पूजितं ह्यात्मदमात्मधानं लक्ष्मीनृसिंहं शरणं प्रपद्ये। अघोऽभिलेखारूढशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्यः समालिङ्गितवामभागं लक्ष्मीनृसिंहं शरणं प्रपद्ये। लक्ष्मीनृसिंहार्चनह्यष्टचित्तः भक्त्यैव वेदान्तगुरुर्यतीन्द्रः लक्ष्मीनृसिंहस्य शुभां प्रपत्तिं चक्रे जनानां निखिलार्थसिद्ध्यै लक्ष्मीनृसिंहार्चनह्यष्टचित्तः भक्त्यैव वेदान्तगुरुर्यतीन्द्रः लक्ष्मीनृसिंहस्य शुभां प्रपत्तिं चक्रे जनानां निखिलार्थसिद्ध्यैति श्री लक्ष्मीनृसिंहप्रपत्तिः समाप्ता।